श्रीकुमारस्तुतिः। विप्रकृतं विप्र उवाच शृणु स्वामिन् वचो मेद्य कष्टं मे विनिवारय सर्वब्रह्माण्डनाथस्त्वमतस्ते शरणं गतः अजमेधाद्वारं कर्तुमारम्भं कृतवानहं सोजो गतो गृहान् मे हि त्रोटयित्वा स्वबन्धनं न जाने स गतः कुत्रान्वेषणं तत्कृतं बहु न प्राप्तो तस्य बलवान् भङ्गो भवति मे क्रतोः त्वयि नाते सति विभो यज्ञभङ्ग कथं भवेत् विचार्यैवाखिलेशान् कामपूर्णं कुरुष्व मे त्वां विहाय शरण्यं कम्यायां शिवसुतः प्रभो सर्वब्रह्माण्डनाथं हि सर्वामरसुसेवितं दीनबन्धुर्दया सिन्धुः सुसेव्या भक्तवत्सलः हरिब्रह्मादिदेवैश्च सुस्तुतः परमेश्वरः पार्वतीनन्दनः स्कन्दः परमेकः परन्तपः परमात्मा मदः स्वामी सतांश शरणार्थिनां दीनानाथ महेश शङ्करसुत त्रैलोक्यनाथ प्रभो मायाधीश समागतोऽस्मि शरणं मां पाहि विप्रप्रिय त्वं सर्वप्रभुप्रियः किलविद ब्रह्मादिदेवैस्तुतस्त्वं मायाकृतिरात्मभक्तसुखदो रक्षापरो मायिकः भक्तप्राणगुणाकर स्त्रिगुणतो भिन्नोऽसि शम्भुप्रियः शम्भुः शम्भुसुतः प्रसन्नसुखदः सच्चित्स्वरूपो महान् सर्वज्ञस्त्रिपुरन शङ्करसुतः सत्प्रेमवश्यः सदा शक्वक्त्रः प्रियसाधुरानतप्रियः सर्वेश्वरः शङ्करः साधुद्रोहकरग्न शङ्करगुरो ब्रह्माण्डनाथो प्रभुः सर्वेषामरादिश सेवितपदो मां पाहि सेवाप्रिय वैरिभयङ्कर शङ्कर जनशरणस्य वन्दे तव पदपद्मं सुखकरणस्य विज्ञप्तिं मम कर्णे स्कन्दनिदेहि निजभक्तिं जनचेतसि सदा विदेहि करोति किं तस्य बलिविपक्षो दक्षोऽपि पक्षो भयापार्श्वगुप्तः किं तच्चकोऽप्यामिषभक्षको वा त्वं रक्षको यस्य सदक्षमाणः विबुधगुरुरपि त्वां स्तोतुमीशो न हि स्यात् कथय कथमहं स्यां मन्दबुद्धिर्वराज्यः शुचिरनार्तो यादृशस्तादृशो वा पदकमलपरागं स्कन्दते प्रार्थयामि हे सर्वेश्वर भक्तवत्सल कृपासिन्धो त्वदीयोऽस्म्यहं भृत्यः स्वस्य न सेवकस्य गणपस्यागः शतं सत्प्रभो भक्तिं क्वापि कृतां मनागपि विभो जानासि भृत्यार्तिः त्वत्तो नास्य परोविता न भगवन् मत्तो नरः पामर कल्याणकर्ता कलिकल्मषग्नः कुबेरबन्धुः करुणार्धचित्तः त्रिषट्कनेत्रो रसवक्त्रशोभी यज्ञं प्रपूर्णं कुरु मे गुहं त्वं रक्षकस्त्वं त्रिलोकस्य शरणागतवत्सलः यज्ञकर्ता यज्ञभर्ता हरसे विघ्नकारिणां विघ्नवारणसाधूनां सर्गकारण सर्वतः पूर्णं कुरु ममेशान सुतयज्ञ नमोऽस्तु ते सर्वत्राता स्कन्दहि त्वं सर्वज्ञाता त्वमेव हि सर्वेश्वर स्वमीशानो निवेश सकलावनः सङ्गीतज्ञस्त्वमेवासि वेदविज्ञः परः प्रभुः सर्वस्ताता विधाता त्वं देवदेवः सतां गतिः भवानी नन्दनः शम्भुतनयो वयुनः स्वराट् ध्याता ध्येयः पितॄणां हि पिता योनिः सदात्मनाम् इति श्रीशिवमहापुराणे रुद्रसंहितायां कुमारखण्डे षष्ठोऽध्याये श्रीकुमारस्तुतिः।